प्रकृतिपदेन अत्र कारणमात्रस्य ग्रहणं। तो पूर्वं यद् उदाहरणं दत्तं यद् ब्रह्मणः प्रजाः प्रजायन्ते, तो प्रजायन्ते इति यत् क्रियावाचकं पदं विद्यते तस्याः क्रियायाः कर्तुरिति प्रजा, तस्याः प्रजायाश्च कारणं किमस्ति? ब्रह्मणः इति। अतः ब्रह्मणः किं कारणं? यद्यपि वेदान्तशास्त्रे उपादान कारणमस्ति, अतः केनचित् आचार्येण उक्तं यद् प्रकृतिपदेन अत्र उपादान कारणस्य ग्रहणं। भवतु नाम अस्मिन् प्रयोगे एतद् वाक्ये तो न काचित् विप्रतिपत्तिः, यतोहि क्रियावाचकं पदं जातमस्ति यत्र प्रजायन्ते इति। प्रजायन्ते इति क्रियावाचकस्य पदस्य कर्ता अस्ति प्रजा इति। प्रजायाः कारणं किमस्ति? तो प्रजायाः कारणमस्ति ब्रह्म इति। अतः कर्तुः यद् कारणं या प्रकृतिः अर्थात उपादान कारणं, तस्मिन् उपादान कारणे पंचमी विभक्ति अपादान संज्ञा अपादानत्वात् पंचमी ब्रह्मणः प्रजाः प्रजायन्ते। अत्र पूर्वं यद् मया उक्तं यद् प्रकृतिपदेन अत्र उपादान कारणं, तो न हि मात्र उपादान कारणस्यैव प्रकृतिपदेन स्वीकर्तव्यं, किन्तु कारणमात्रस्य स्वीकर्तव्यं। यथा पुत्रात् प्रमोदः जायते, तो पुत्रात् प्रमोदः जायते इत्यत्र जनिधातोः कर्ता विद्यते प्रमोदः इति। तस्य प्रमोदस्य उपादान कारणं पुत्रः नास्ति, किन्तु सहकारी कारणं विद्यते। एवञ्च यदि अत्र उपादान कारणं प्रकृतिपदेन मातृउपादान कारणस्यैव ग्रहणं क्रियते, मातृउपादान कारणमेव स्वीक्रियते चेत् तदा ब्रह्मणः प्रजाः प्रजायन्ते इत्यत्र तु न काचित् विप्रतिपत्तिः, किन्तु पुत्रात् प्रमोदः जायते इत्यत्र पुत्रपदात् पंचमी विभक्तिः न भविष्यति, यतोहि पुत्र प्रमोदयोर्मध्ये उपादान कारणता नास्ति। अतः अत्र निष्कर्षेण इदमेव ज्ञातव्यं यद् अत्र प्रकृतिपदेन कारणमात्रस्य ग्रहणं, न हि मात्र उपादान कारणस्यैव ब्रह्मणः प्रजाः प्रजायन्ते इति। भुवः प्रभवः, भूधातोः संपदादित्वात् किप् प्रत्ययः। भूधातोः संपदादित्वात् किप् प्रत्ययः। किप् प्रत्ययस्य सर्वापहारी लोपः षष्ठ्यैकवचने भुवः इति रूपम्। प्राउपसर्गक भूधातोः हृदोरप इत्यनेन सूत्रेण अप प्रत्ययः यदा भवति तदा भवः इति रूपम्। भवः इति प्रथमैकवचने, भुवः इति षष्ठ्यैकवचने। भुवः इत्यत्र संपदादिभ्यः किप् इत्यनेन सूत्रेण किप् प्रत्ययः। प्रभवः इत्यत्र हृदोरप इत्यनेन अप प्रत्ययः। तो प्रभवः इत्यस्य अर्थः अस्ति प्रथम प्रकाशः। प्रथम प्रकाशकत्वेन ज्ञानम् इति प्रभवः इत्यस्य अर्थः। और भुवः अर्थात उत्पत्ति रूपः अर्थः। भूधातुः उत्पत्ति रूपे अर्थे विद्यते। तो भुवः यह कर्ता, भूधातोः यह कर्ता तद कर्तृत्वेन विवक्षितस्य, तद कर्तृत्वेन ज्ञायमानस्य प्रथम ज्ञानं यस्मिन् अधिकरणे भवति तद अधिकरणस्यैव अत्र अपादान संज्ञा। यथा हिमवतः, उदाहरणम् अस्य दत्तं, हिमवतः गंगा प्रभवति। हिमवतः अर्थात हिमालयात् गंगा प्रभवति। तो हिमवतः गंगा प्रभवति इत्यत्र यथा भवद्भिः श्रुतं यद्
राजा सगरेण तपस्या कृता तस्याः उस तपस्या से प्रसन्न होकर के तया तपस्या प्रसन्नी हुय गंगा आगतवती। तो प्रथमं कुत्र आगतवती? शंकरस्य जटासु, अनंतरम पृथिव्याम आगतवती। तो गंगा की उत्पत्ति का स्थान हिमवान नहीं है। अगर गंगा की उत्पत्ति का स्थान हिमवान मान लिया जाए तो जनि कर्तु प्रकृति से ही अपादान संज्ञा हो जाएगी, फिर भुवः प्रभवः इस सूत्र की कोई आवश्यकता नहीं होगी। इसलिए प्रभवः प्रथम प्रकाशः। तो प्रथम ज्ञानम, गंगायाः प्रथम ज्ञानम हिमवतः इत्यत्र, अर्थात हिमवती जातम। अतः यत्र भूधातोः कर्तृत्वेन विद्यते गंगा, तस्याः गंगायाः प्रथम ज्ञानम यस्मिन् अधिकरणे जातम, तो हिमवती जातम। अतः हिमवतः हिमवत पदस्य अपादान संज्ञा अपादानानन्तरं तत्र पंचमी विभक्ति ही भवति। अतः तदेव उक्तं भवनं भूः भूकर्तुः प्रभवः, भूकर्तुः प्रभवः, अर्थात उत्पत्तेः यः प्रथम मन भूधातोः यः कर्ता तस्य च कर्तृत्वेन विवक्षितस्य यत्र प्रथम ज्ञानं तदधिकरणी भूतस्यैव अपादान संज्ञा हिमवतः गंगा प्रभवति। तत्रैव अग्रे लिखितं प्रथम प्रकाशते इत्यर्थः। अग्रिमं वार्तिकं विद्यते लेब लोपे कर्मणि अधिकरणे च। लेब लोपे, लेप प्रत्ययस्य लोपे सति लेवन्तो यो धातुः तद्धात्वर्थ क्रिया निरूपितं यद कर्मत्वम् अथवा यद अधिकरणत्वं च तत्र कर्मणि अधिकरणे च पंचमी विभक्ति भवति। यथा प्रासादात् प्रेक्ष्यते, अत्र प्रासादम आरुह्य प्रेक्ष्यते। तो आंग उपसर्ग रुह धातोः अक्त्वा लेप प्रत्यय कृते सति आरुह्य इति प्रयोगः प्रासादम आरुह्य प्रेक्ष्यते। तो अत्र आरुह्य इति पदस्य लेवन्त इत्यस्य लोपः जातः। तो लेप प्रत्ययस्य या प्रकृतिः, लेप प्रत्ययस्य या प्रकृति भूतो धातुः तद्धातुर्थ क्रिया निरूपितं कर्मत्वं विद्यते कुत्र? प्रासादे। तस्मिन् प्रासादे तस्य प्रासाद पदस्य अपादान संज्ञा सति पंचमी विभक्ति भवति। अत्र लिखितं प्रासादात् प्रेक्ष्यते। अयमेव आसनात् प्रेक्ष्यते, आसने उपविश्य प्रेक्ष्यते। यदि ईक्षते अर्थात मार्जनं कर्तुम् इच्छति चेत् तदा तु तस्य उपरि गच्छत्येव। तो आसनम् आसने उपविश्य प्रेक्ष्यते। अत्र लेवन्तस्य लोपः उपविश्य इत्यस्य तस्य अधिकरणं विद्यते आसनमिति। अतः अधिकरणवाचक आसनपदात् पंचमी विभक्ति आसनात् प्रेक्ष्यते इति। तदेव लिखितम् आसने उपविश्य प्रेक्ष्यते इत्यर्थः। एवमेव स्वसुरात् जिह्रेति, बधू स्वसुरात् जिह्रेति। तो स्वसुरात् जिह्रेति अर्थात स्वसुरं वीक्ष्य जिह्रेति, स्वसुरं वीक्ष्य जिह्रेति। तो ह्रिय लज्जायां, तो लज्जायाः कारणं किमस्ति? लज्जायाः कारणमस्ति तद् दर्शनं। यावत् तस्य दर्शनं न भवति, यावत् तस्य प्रत्यक्षो न भविष्यति, तावद् लज्जा किमर्थं लज्जा करिष्यते? एवञ्च अत्र स्वसुरं वीक्ष्य जिह्रेति। तो लेवन्त लेप प्रत्ययन्तः या वीक्ष्य धातु वर्तते तस्य लोपः वीक्षित्यसो, किन्तु तत् प्रकृतिभूतो यो ईक्ष्य धातुः तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते स्वसुरपदे। अतः तत्र पंचमी विभक्ति स्वसुरात् जिह्रेति। अतएव लिखितं स्वसुरं वीक्ष्य इत्यर्थः।
एवमेव गम्यमानापि क्रिया कारक विभक्ति नाम प्रयोजिका, अर्थात यस्मिन् वाक्ये क्रियावाचकस्य पदस्य प्रयोगः नास्ति किंतु क्रियायाः प्रतीतिः जायते। इयमेव गम्यमानता। गम्यमानता किमस्ति? प्रतीयमानता, अर्थात तस्य प्रयोगः नास्ति, क्रियावाचकस्य पदस्य प्रयोगः नास्ति, प्रयोगाभावेपि क्रियावाचकस्य प्रतीतिः जायते। अतः तत्रापि पंचमी विभक्ति भवति, यथा कस्मात् त्वं। तो नद्याः अर्थात आगच्छामि, तो आगच्छामि इति क्रियावाचकस्य। किसी ने पूछा कहाँ से आ रहे हो, तो उत्तर दिया नदी से आ रहा हूँ। तो कस्मात् त्वं, कहाँ से तुम आ रहे हो, यही ध्वनित होता है। उत्तर दिया नद्याः। तो नदी पदोत्तर काचित क्रियापि न प्रयुज्यता, काचित क्रियायाः प्रयोगः नास्ति। किसी क्रिया का यहाँ प्रयोग नहीं है, लेकिन आगमन क्रिया की प्रतीति हो रही है। अतः ये गम्यमाना क्रिया हुई, और गम्यमाना भी क्रिया कारक विभक्ति प्रयोजिका भवति। ततः पंचमी, तो उससे पंचमी हो गई। तो कारक विभक्ति नाम निमित्तम, तो यस्मात् क्रिया गम्यमाना भवति, तो नदी इस वाचक पद से क्रिया की गम्यमानता है, अतः वो उससे भी पंचमी विभक्ति होती है, नद्याः। यतश्च अध्वकाल नियमानं ततः पंचमी। स्वः पाठयिष्यामि।